श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम्। श्रीकृष्णः कमलानाथो वासुदेवः सनातनः। वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः। श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः। चतुर्भुजात्तचक्रासी गदा शङ्खाद्युदायुधः। देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः। यमुनावेगसंहारी बलभद्रप्रियानुजः। पूतनाजीवितहरः शकटासुरभञ्जनः। नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः। नवनीतविलिप्ताङ्गो नवनीतनटो नघः। नवनीतनवाहारो मुचुकुन्दप्रसादकः। षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः। शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः। वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः। तृणीकृततृणावर्तो यमलार्जुनभञ्जनः। उत्तालतालभेत्ता च तमालश्यामलाकृतिः। गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः। इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः। वनमाली पीतवासाः परिजातापहारकः। गोवर्धनाचलो धर्ता गोपालः सर्वपालकः। अजो निरञ्जनः काम जनकः कञ्जलोचनः। मधुहा मधुरानाथो द्वारकानायको बली। वृन्दावनान्तसञ्चारी तुलसीदामभूषणः। स्यमन्तकमणेर्हर्ता नरनारायणात्मकः। कुब्जाकृष्णाम्बरधरो मायी परमपूरुषः। मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः। संसारवैरीकंसारिर्मुरारिर्नरकान्तकः। अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः। शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः। विदुराक्रूरवरदो विश्वरूपप्रदर्शकः। सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी। सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः। जगद्गुरुर्जगन्नाथो वेणुनादविशारदः। वृषभासुरविध्वंसी बाणासुरकरान्तकः। युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः। पार्थसारथिरव्यक्तो गीतमृतमहोदधिः। कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः। दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः। नारायणः परं ब्रह्म पन्नगाशनवाहनः। जलक्रीडासमासक्तो गोपीवस्त्रापहारकः। पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः। सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः। एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम्। कृष्णनामामृतं नाम परमानन्दकारकम्। अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम्। श्रीकृष्णः कमलानाथो वासुदेवः सनातनः। वसुदेवात्मजः पुण्यो
लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदा शङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदा शङ्खाद्युदायुधः
देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः
शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः
नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः
वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः
गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः
परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः
मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः
कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासी गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मथुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसमप्रभः इलापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः परिजातापहारकः गोवर्धनाचलो धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकाचूरचाडूर मल्लयुद्धविशारदः संसारवैरीकंसारिर्मुरारिर्नरकान्तकः
मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बर्हिबर्हावतंसकः पार्थसारथिरव्यक्तो गीतमृतमहोदधिः कालीयफणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघ्नं परमायुष्यवर्धनम् इति श्रीपद्मपुराणे उत्तरखण्डे श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।